अभिवादये अहमस्मि गवीषद् द्विवेदी अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य आन्ध्रप्रदेश ओडिशा राज्ययोः यात्रां कुर्यात्। प्रथमे दिने असौ आन्ध्रप्रदेशे 2 लक्षकोट्यधिकानां विकासपरियोजनानां शुभारम्भं कुर्यात्। विशाखापट्टनमित्यत्र अपि जनसभां सम्बोधयेत् असौ। ओडिशा राज्ये समारप्स्यमाणे प्रवासी भारतीय दिवस समारोहे विदेशमन्त्री डॉ एस जयशंकरः कुर्यात् सहभागम्। 50तः अधिकेभ्यः देशेभ्यः एकत्रिताः भवेयुः प्रवासी भारतीयाः। रक्षामन्त्री राजनाथ सिंहः अद्य मालदीव देशस्य रक्षामन्त्रिणा सह कुर्यात् द्विपक्षीयम् उपवेशनम्। मालदीव देशस्य रक्षाबलानां क्षमताः वर्धयितुम् अथ रक्षापरियोजनाः समेत्य रक्षासहयोगेन सम्बद्धानां विशेषपक्षाणां भवेत् अत्र समीक्षणम्। एकः देशः एकं निर्वाचनम् इत्यनेन सम्बद्धे संशोधनविधेयके अद्य संयुक्तसंसदीयसमितेः प्रथमम् उपवेशनम्। विधिन्यायमन्त्रालयस्य प्रतिनिधयः समितेः समक्षं कुर्युः सूचनानुपस्थापनम्। रॉकेट अथ स्पेस क्राफ्ट इत्येतयोः विशेषज्ञः डॉ वी नारायणन् वर्यः भविष्यति। इसरो इत्यस्य संघटनस्य नूतनाध्यक्षः। जानवरी मासस्य 14 दिनाङ्के असौ डॉ एस सोमनाथ वर्यस्य स्थानं स्वीकुर्यात्। प्रधानमन्त्री नरेन्द्र मोदी अद्य आन्ध्रप्रदेशस्य यात्रां कुर्यात्। एतस्मिन् अवसरे प्रधानमन्त्री अद्य विशाखापत्तनम् इत्यत्र 2 लक्षकोट्यधिकरूप्यकाणां विकासपरियोजनानां लोकार्पणं शिलान्यासं च कुर्यात्। प्रधानमन्त्री विशाखापत्तनम् इत्यस्य समीपे पुदीमदका इत्यत्र अत्याधुनिकस्य एनटीपीसी ग्रीन एनर्जी लिमिटेड इत्येतस्य ग्रीन हाइड्रोजन हब इत्याख्यायाः परियोजनायाः आधारशिलाम् अपि स्थापयेत्। राष्ट्रीय हरित हाइड्रोजनाभियानान्तर्गतम् एतत् प्रथमं ग्रीन हाइड्रोजन हब इत्यस्ति। एतस्यां परियोजनायां प्रायः 85,000,000,000 राशिः निविष्टः भवेत्। दिल्ली विधानसभा निर्वाचनक्रमः आसन्नः। मुख्य निर्वाचनायुक्तः राजीव कुमारः दिल्ल्यां पत्रकारवार्ताम् आयोज्य दिल्ली मतदानदिनाङ्कान् उदघोषयत्। दिल्ल्यां फेब्रुवरी मासस्य 5मे दिनाङ्के एकस्मिन्नेव चरणे मतदानं भविष्यति अथ फेब्रुवरी मासस्य 8मे दिनाङ्के च मतगणना विधास्यते। It's a single phase election. Date of notification will be 10th of January, Friday. Last date of making nomination will be 17th of January. Scrutiny on 18th of January. Withdrawal 20th. These are the statutory periods of time which is given. Date of poll is 5th and counting is 8th, and 5th again we have very deliberately kept Wednesday. दिल्ल्याम् आहत्य 55.1 मतदातारः सन्ति। एतेषु प्रथमवारं मतदानकर्तॄणां संख्या 8,00,200,000 अस्ति। There are 1.55 crore voters as per the electoral rolls declared yesterday by the CO. 83.49 lakhs male and 71.74 female. Young voters are also 25.89. First time voters are 2.08 lakhs. This is what we are trying everywhere to get new voters. If we look at the PWD voters, there are 830 centenarian voters also. We have worked on transgender voters. We want them to please come and join us. There are 1.0985 plus voters. मुख्य निर्वाचनायुक्तः संसूचितवान् यत् ईवीएम यन्त्रैः सह अनधिकृतं किमपि न जातम्। एतत् सम्बद्धाः आरोपाः निराधाराः सन्ति।
अथ निर्वाचनार्थम् ईवीएम यन्त्राणि पूर्णतया सुरक्षितानि सन्ति। असौ एतदपि उक्तवान् यत् प्राचीनपद्धतेः पेपर बैलेट इत्येतस्य पुनरानयनम् अनुचितमस्ति। एतदर्थं प्रश्नकर्तॄणाम् उद्देश्यं वस्तुतः निर्वाचनप्रक्रियायाः शिथिलीकरणमस्ति। There is no question of introducing virus or bug in the EVM. There is no question of invalid votes in the EVM. No rigging is possible. High Court and Supreme Court is saying continuously in different judgments which are here. No alteration in results is possible by activating a Trojan horse or a virus. Evidence inspires confidence of the court that they are tamper-proof. What else can be said? EVMs are foolproof devices for counting. Allegations of tampering are baseless. रक्षामन्त्री राजनाथसिंहः अद्य मालदीव देशस्य रक्षामन्त्रिणा सह द्विपक्षीयम् उपवेशनं कुर्यात्। मालदीव देशस्य रक्षाबलानां क्षमताः वर्धयितुम् एतस्य प्रमुखमुद्देश्यं भवेत्। अथ रक्षापरियोजनाः समेत्य रक्षासहयोगेन सम्बद्धानां विशेषपक्षाणाम् अपि अत्र समीक्षणं भवेत् इति कथ्यमानमस्ति। भारते राष्ट्रियमानकस्य निर्धारणाय विद्यमानसंस्थायाः भारतीयमानक ब्यूरो इत्येतस्याः 78तमः स्थापनादिवसः दिल्ल्यां समायोजितं गतः। एतस्मिन् अवसरे आयोजिते कार्यक्रमे पञ्चसंस्थानैः सह सहमतिपत्राणि हस्ताक्षरितं गतानि। कार्यक्रमे सहभागितां कुर्वन् केन्द्रीयमन्त्री प्रह्लाद जोशी उक्तवान् यत् प्रधानमन्त्रिणः मोदिनः अपेक्षा अस्ति यत् अस्माकं मानकाः विश्वे सर्वोत्तमाः स्युः। एतदर्थं भारतीयमानक ब्यूरो इति संस्थानम् अनवरतं कार्यं कुरुते। विगतेषु 10 वर्षेषु एतस्यां दिशि तीव्रगत्या कार्यं समनुष्ठीयमानम् अस्ति इति। 78th फाउंडेशन डे है BIS फ्रॉम 1948 टू टिल डेट, तो बहुत ही अचीवमेंट किया है। ऐसे तो हम सभी क्षेत्रों में आगे बढ़ रहे। जो प्रधानमंत्री जी का अपेक्षा है, इच्छा है कि आवर स्टैंडर्ड्स बिकम द इंटरनेशनल स्टैंडर्ड्स, तो इसके लिए BIS एंटायर टीम विथ द डायरेक्टर अंडर द डायरेक्टर्स जनरल लीडरशिप एंड मिनिस्ट्रीज गाइडेंस, वी आर ट्राइंग टू वर्क towards that direction to achieve that goal. वार्ताक्रमे अथ महाकुंभ संबद्धा काचित् वार्ता। प्रयागराजे महाकुंभमेलकस्य आरम्भार्थं कतिपयदिनानि एव अवशिष्टानि सन्ति। एतस्मिन् क्रमे मेलाक्षेत्रे साधूनां सन्यासिनां सहस्राधिकानां श्रद्धालूनां च प्रयागराजागमनं प्रवर्तमानमस्ति। महाकुंभात् पूर्वं नागासाधूनाम् अद्भुतम् अनुष्ठानं सर्वान् अपि आश्चर्यान्वितान् करोति। नागासाधुः प्रमोदगिरिमहाराजः महाकुंभमेलके 61 घटानां जलेन स्नानं कृत्वा हठयोगं समाचरति। असौ प्रतिदिनं प्रातः 4 वादने ब्रह्ममुहूर्ते एतद् अनुष्ठानं समाचरति। हम नागा लोग हैं, ये सन्यासी नागा है। हमारा तो जो है ये युगों से तपस्या करना हमारा कर्म है, हम करते आए हैं। हमारे गुरु पूर्वों ने करते आए हुए उस परंपरा को लेके हम भी आगे बढ़ रहे हैं और करते आए हैं और करते रहेंगे। हाँ, अभी भी कर रहे हैं। रही बात मटके का स्नान का, तो रात को एक्चुअली ये 41 डेज का होता है, लेकिन यहाँ महाकुंभ मेले के अंदर जो है समय का और जगह का वो होने के वजह से हमने इसको 21 डेज का रख दिया। तो इसमें क्या अचानक जो है पहले दिन से ही 51 घड़े से जो है हमारा जलधारा चालू हुआ। रात को भर के रख देते हैं और सुबह आपके सामने आपने प्रक्रिया देखी, सब लोग मेरे ऊपर डालते हैं, मैं वहाँ बैठ जाता हूँ। उसको आप जलाभिषेक बोले। रॉकेट अथ स्पेसक्राफ्ट इत्येतयोः विशेषज्ञः डॉक्टर वी नारायणन् वर्यः इसरो इति संघटनस्य नूतनः अध्यक्षः भविष्यति। जनवरी मासस्य 14 दिनाङ्के असौ डॉक्टर एस सोमनाथ वर्यस्य स्थानं स्वीकरिष्यति।
एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।